अथ शनैश्चरकृता नरसिंहस्तुतिः। श्रीकृष्ण उवाच सुलभो भक्तियुक्तानां दुर्दर्शो दुष्टचेतसाम् अनन्यगतिकानां च प्रभुर्भक्तैकवत्सलः। शनैश्चरस्तत्र नृसिंहदेवस्तुतिं चकारामलचित्तवृत्तिः प्रणम्य साष्टाङ्गमशेषलोककिरीटनीराजितपादपद्मम्। शनिरुवाच यत्पादपङ्कजरजः परमादरेण संसेवितं सकलकल्मषराशिनाशम् कल्याणकारणमशेषनिजानुगानाम् सत्वं नृसिंहमयि धेहि कृपावलोकम्। सर्वत्र चञ्चलतया स्थितयापि लक्ष्म्या ब्रह्मादिवन्द्यपदया स्थिरयान्यसेवी पादारविन्दयुगलं परमादरेण सत्वं नृसिंहमयि धेहि कृपावलोकम्। यद्रूपमागमशिरः प्रतिपाद्यमाद्यम् आध्यात्मिकादिपरितापहरं विचिन्त्यम् योगीश्वरैरपगताखिलदोषसङ्घैः सत्वं नृसिंहमयि धेहि कृपावलोकम्। प्रह्लादभक्तवचसा हरिराविरास स्तम्भे हिरण्यकशिपुं य उदारभावः ऊर्वोर्निधाय तदुरो नखरैर्ददार सत्वं नृसिंहमयि धेहि कृपावलोकम्। यो नैजभक्तमनलाम्बुधिभूधरोग्रभङ्गप्रघातविशदन्ति सरीसृपेभ्यः सर्वात्मकः परमकारुणिको ररक्ष सत्वं नृसिंहमयि धेहि कृपावलोकम्। यन्निर्विकारपररूपविचिन्तनेन योगीश्वरा विषयवीतसमस्तरागाः विश्रान्तिमापुरविनाशवतीं पराख्याम् सत्वं नृसिंहमयि धेहि कृपावलोकम्। यद्रूपमुग्रमरिमर्दनभावशाली सञ्चिन्तनेन सकलाघविनाशकारी भूतज्वरग्रहसमुद्भवभीतिनाश सत्वं नृसिंहमयि धेहि कृपावलोकम्। यस्योत्तमं यश उमापतिपद्मजन्मशक्रादिदैवतसभासु समस्तगीतम् शक्त्यैव सर्वशमलप्रशमैकदक्षम् सत्वं नृसिंहमयि धेहि कृपावलोकम्। श्रीकृष्ण उवाच एवं श्रुत्वा स्तुतिं देवः शनिना कल्पितां हरिः उवाच ब्रह्मवृन्दस्थं शनिं सद्भक्तवत्सलम्। नरसिंह उवाच प्रसन्नोऽहं शने तुभ्यं वरं वरयशोभनम् यं वाञ्छसि तमेव त्वं सर्वलोकहितावहम्। शनिरुवाच नरसिंहत्वं मयि कृपां कुरु देवदयानिधे मद्वासरस्तव प्रीतिकरः स्याद्देवतापते। मत्कृतं त्वत्परं स्तोत्रं शृण्वन्ति च पठन्ति च सर्वान् कामान् पूरयतां त्वं तेषां लोकभावना। नरसिंह उवाच तथैवास्तु शनेऽहं वै रक्षो भुवनमास्थितः भक्तकामान् पूरयिष्ये त्वं ममैकं वचः शृणु। त्वत्कृतं मत्परं स्तोत्रं यः पठेत् शृणुयाच्च यः द्वादशाष्टमजन्मस्थात् त्वद्भयं मास्तु तस्य वै। शनिर्नरहरिं देवं तथेति प्रत्युवाचः ततः परमसन्तुष्टा जयेति मुनयो वदन्। शनैश्चरस्याथ नृसिंहदेवसंवादमेतत्स्तवनं च मानवः शृणोति यः श्रावयते च भक्त्या सर्वाण्यभीष्टानि च विन्दते ध्रुवम्। इति शनैश्चरकृत नरसिंहस्तुतिः।